सुनायवीरी अस्मद्गुरोर्भवतो हृदयसिन्धो रामानुजस्य शरणं शरणं प्रपद्ये मातापिता युवतयस्तनया विभूतिः सर्वं यदेव देवैरवदन्मयानाम् आज्यस्य नामपदे फलाभिरामं श्रीमतदङ्गिरकरं परमानि मोर्ध्ना योगन्तरस्य महदामयवन्दनादाः श्रीभक्तसागरपदयेकयोगिवाः भक्तानैरप्रकारहीतनिष्ठान् श्रीमत्पराङ्गिरपतिं धरतोऽस्मिन् देवात्मा विश्वरूपापदको दन्ति नानामन्येतपोद्धन्तनानादेशन्मानस्वागपुस्तदैको शुक्लां यायेतसर्वविघ्नोपजान्ति विश्वसर्वप्राध्यावानदित्यावरस्यदं विघ्नं दिग्गन्धरतं विश्वक्तेनन्दमात्रे विश्वेश्वरामरवाभ्यां न्यायवी ध्रुवङ्गलां नयो नमस्करणानन्दा धवतो देवङ्गलां नावस्तेजां पराभवाः येषामिन्दीवरश्यामो देष्टो जनार्दनाः आपदामहत्तारं धातारं सर्वसम्पदां लोकाभिरामन्त्रीनामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वाददादिके शरण्ये त्र्यम्बकं देवी नारायणी नमोऽस्तुते ॐ लक्ष्मीनारायणाभ्यो नमः सतीपुरन्दराभ्यो नमः अनिलदुष्टाभ्यो नमः वाणीरनगर्वाभ्यो नमः सीतारामाभ्यो नमः सर्वेभ्यो वैष्णवेभ्यो महाभागवतेभ्यो नमः इति नमस्कारं कुर्यात् उत्तिष्ठन्तभूतवसाकाय यदि भूमिमारकाः ॐ शुभः ॐ महः ॐ जनः ॐ तवः ॐ दक्षं ॐ तत्रवरेण्यं भर्गो देवस्य देवहि धियो यो नः प्रचोदयात् नेत्रामाचम्यं धृत्वा आचम्या ॐ मद्गदाय नमः ॐ अनन्दाय नमः ॐ गोविन्दाय नमः ॐ केतवाय नमः ॐ नारायणाय नमः ॐ माधवाय नमः ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ गिरिधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभदामोदरसङ्कष्टे